वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते सर्वेभ्यः स्वागतं व्याहरामि। अहं श्रीपाद सत्यनारायणमूर्तिः। अद्य लघुशब्देन्दुशेखरे शब्दाधिकारे अजन्तभागे घेर्ङिति इति सूत्रादारभ्य सुसखि शब्दविचारपर्यन्तं पाठयामि। अस्य पाठस्य मुख्याः अंशाः भवन्ति घेर्ङिति इति सूत्रस्य व्याख्यानं, ङसिङसोश्च इति सूत्रस्य व्याख्यानं। घेर्ङिति घेर्ङि इति न्यासः, ङसिङसोश्च एङः इत्यनुवर्तते, समसंख्याकत्वं वा यथासंख्यसूत्रं प्रवर्तते वा इत्यादि विचाराः। द्वितीयः अंशः अच्च घेः अत्। अत् इति मुखसुखार्थं तकारः उच्चारितः, मुखसुखार्थं उच्चारितानामपि इत्संज्ञालोपौ इति विचारः। तृतीयः अंशः अनङ्सौ अलोञ्च्यात् पूर्वोपधा हल्ङ्याभ्यो दीर्घात् सुतिस्य प्रोक्तं हल् इति सूत्राणां व्याख्यानं। चतुर्थः अंशः सुसखि शब्दविचारः। सुसखि शब्दस्य घिसंज्ञा अस्ति वा न वा इति। तत्र प्राचीनमतम्। अन्तिमः अंशः सुसखि शब्दस्य घित्वविषये नव्यमतम्। एते अस्य पाठस्य मुख्याः अंशाः। उपोद्घातः घेर्ङिति घिसंज्ञकस्य ङिति सुपि गुणः। अस्य सूत्रस्य स्थाने घेर्ङि इति न्यासः भवतु इति विचारः। यदि घेर्ङि न्यासः क्रियते तर्हि मत्याम् आण्णद्याः आडागमः न स्यात् इति आक्षेपः। ङसिङसोश्च एङः इत्यनुवर्तते, एङः ङसिङसोः समसंख्याकत्वेन यथासंख्यं प्रवर्तते वा न वा इति। यथासंख्यं न भवति इति सिद्धान्तितं। ततः अच्च घेः इदुद्भ्याम् इति सूत्रं तत्र अनुवर्तते। अत् इति औत् इति मुखसुखार्थस्यापि इत्संज्ञालोपौ प्रवर्तेते इति। उच्चारणार्थानाम् इत्संज्ञां विनैव निवृत्तिः इति केषाञ्चिन् मतं। तत्र विचारः। ततः अनङ्सौ अलोञ्च्यात् पूर्वोपधा हल्ङ्याभ्यो दीर्घात् इति सूत्राणां व्याख्यानं। सुसखि शब्दस्य घित्वम् अस्ति वा न वा इति। अर्थात् अत्र मतभेदः वर्तते। घिसंज्ञा सुसखि शब्दस्य शेषोघ्यसखि असखि इति पर्युदासः वर्तते। तत्र सुसखि शब्दस्य अयं पर्युदासः न प्रवर्तते, घित्वं प्रवर्तते इति हरदत्त दीक्षितादीनां मतं। वर्णस्य घिसंज्ञा इति एकः पक्षः। तस्मिन् पक्षे सखि भिन्नावयवौ यौ इदुतौ तयोः घिसंज्ञा। तदन्त संज्ञा पक्षे सखि भिन्नौ यवर्णो वर्णान्तौ इति तदन्त संज्ञा पक्षे अर्थः। पक्षद्वयेपि सुसखि शब्दस्य घिसंज्ञा प्रवर्तते इति प्राचीनानां मतं। शेखरकारस्य अन्यः आशयः। कथं सखि शब्दस्य कुत्र असखि, तत्र सखि शब्दस्य तदवयवे लक्षण। वर्णसंज्ञापक्षे सख्यवयव भिन्नयोः इदितोः। अत्र लक्षणास्वीकारे भाष्यं प्रमाणत्वेन प्रदर्शितम्। एवं सख्यवयव भिन्नौ यौ यवर्णो वर्णौ तदन्तयोः तदन्त संज्ञापक्षे पक्षद्वयेपि अत्र घिसंज्ञा न भवति इति नागेशस्य आशयः। घेर्ङिति घेः ङिति घिसंज्ञकस्य सुपि इत्यनुवर्तते। घिसंज्ञकस्य ङिति सुपि गुणः स्यात्। ङिति सुपि
इत्युक्तं। यदि सुपीति पदस्य अनुवृत्तिः न स्यात् तदानीं पटु शब्दात् ओतो गुणवचनात् ङीष् प्रत्ययः। इदानीं ङीष् ङित् भवति। यदा ङित् भवति तदानीं घेर् ङिति अनेन सूत्रेण ङित् प्रत्यय परत्वेन गुणः प्रसज्येत। तद्वारणाय किमुक्तं ङिति सुपि। अत्र ङीष् ङित् तथापि सुप् न भवति। अतः पटु ङीष् इति स्थले गुणः वारितः। अत्र आक्षेपः क्रियते घेर् ङिति इति सूत्रस्य स्थाने घेर् ङि इत्येव भवतु। ङि ङकारादौ प्रत्यये परे तदेव भवतु। आङ् अयाच् अयाराणाम् उपसंख्यानम् इति वार्तिकम्। तेन वार्तिकेन टाप् प्रत्ययस्य आङ् अयाच् अयार् आदेशाः। इदानीम् अनेन वार्तिकेन टा आङ् आदेशः। तर्हि घेर् ङि इत्युक्तौ अयं ङकारादिः न भवति किल इत्युक्तौ आङ्गः स्थाने ङा इति न्यासः क्रियते। एवञ्च प्रबाहु शब्दः तस्मात् टा प्रत्ययः ङादेशः। ङादेशे घेर् ङि अनेन सूत्रेण अनेन न्यासेन गुणः भवति। अवादेशे घे प्रवाहवा अनेन न्यासकरणेन प्रवाहवा। अत्र घेर् ङिति इति न्यासेन गुणः सिद्ध्यति, प्रवाहवा इति रूपं सिद्ध्यति किल इति आक्षेपः कृतः। समाधानमुच्यते यदि घेर् ङि न्यासः क्रियते तदानीम् आन्नद्याः अत्रापि ङि इत्यस्य अनुवृत्तिः स्यात्। तदानीम् अर्थः कथं वर्तते? ङकारादौ प्रत्यये परे आडागमः एवमर्थः स्यात्। तदानीं मतिशब्दः तस्मात् ङिप्रत्ययः ङेरां नद्यां नीभ्यः तेन सूत्रेण ङेः आम् स्थानिवद्भावेन ङादित्वं सम्पादनीयम्। परन्तु ङादित्वस्य अल्धर्मत्वेन अनल्विधौ इति निषेधः। तदानीं ङादित्वं नास्ति। नो चेत् अत्र आनद्याः आटः अप्रवृत्तिः। यदि आटः अप्रवृत्तिः तदानीं नुडापत्तिः दोषः। ह्रस्वनद्यापो नुड् नुडापत्तिः दोषः। यथा न्यासे दोषः नास्ति। इदानीं कथं वर्तते? घेर् ङिति इति वर्तते। तदानीम् आटा आडागमेन नुटः बाधः। कुतः? आन्नद्याः तत्रापि ङिति इत्यनुवर्तते। आटा नुटः बाधः। एकवारं बाधितः नुडागमः सकृद्गतौ विप्रतिषेधे यद्बाधितं तद्बाधितमेव। पुनः नुडागमस्य प्रवृत्तिः नास्ति। ङसि ङसोश्च एङः इत्यनुवर्तते। अति इत्यपि अनुवर्तते। एङः एङ् ङसि ङस् द्वौ द्वौ समसंख्याकत्वं। तर्हि यथासंख्यं भवति वा? न, यथासंख्यम् अत्र नेष्यते। कुतः? स्वरितत्वाभावात् अत्र यथासंख्यस्य प्रवृत्तिः नास्ति। ङसि ङसोश्च तस्य सूत्रस्य स्थाने ङितश्च इति भवतु। ङितश्च ङितः तदेव पर्याप्तम्। यदि एवं स्यात् तर्हि ऋतवुत् उत्तरसूत्रं वर्तते। तत्रापि ङितः इति अनुवर्तेत। ङसि ङसोः इत्यस्य अनुवृत्तिः न स्यात्। तदानीं ऋदन्तात् ङितः अतिपरे उकारः एकादेशः एवमर्थः स्यात्। तदानीं जाग्रति जागृनिद्राक्षये ततः जागृधातोः लट् प्रथमपुरुष बहुवचनं झिप् प्रत्ययः शप्
शपः लुक् जक्षित्यादयः षट् अभ्यस्तसंज्ञा यदा अभ्यस्तसंज्ञा अदभ्यस्तात् झेः अत् आदेशः सार्वधातुकमपित् अपित् सार्वधातुकं ङद्वत् स्यात् ङद्वद्भावेन इदानीं ङित् प्रत्ययः भवति ङित् अतः ङितः इदानीं किं भवेत् अदभ्यस्तात् रुदन्तात् रतवुत् रदन्तात् ङितः उकारादेशः जागृ अति ङद्वद्भावात् उत्वापत्तिः दोषः अतः ङितः इति न्यासः कर्तुं न शक्यते अच्यघेः ङेरां नद्यां नेभ्यः ङेः इत्यनुवर्तते इदुद्भ्याम् इति औत् इति सूत्रञ्च अनुवर्तते तर्हि सूत्रार्थः कथं वर्तते इदुद्भ्याम् उत्तरस्य ङेः औत् घेः अन्तादेशः अकारः अत्र सूत्रे इदुद्भ्याम् इति पदस्य अनुवृत्तिः न स्यात् तर्हि घेः तस्य पञ्चम्यन्तत्वसम्भावना स्यात् तदानीं कथम् अर्थः स्यात् घेः परस्य ङेः औत् अत्य एवमर्थः स्यात् तर्हि हरौ इत्यादिकं न सिद्ध्येत् तन्मा भूत् तदर्थं किमुक्तम् इदुद्भ्याम् इत्यस्य अनुवृत्तिः कृता इदुद्भ्याम् उत्तरस्य ङेः औत् घेः अकारः अन्तादेशः न तु घेः परस्य एवञ्च इष्टं सिद्ध्यति अत्र अत् औत् अत् इत्यत्र तकारः वर्तते औत् तत्रापि तकारः वर्तते उभयत्रापि उच्चारणसौकर्याय तकारः तत्र योजितः उच्चारणार्थस्यापि इत्संज्ञालोपौ प्रवर्तेते मुख सुखार्धत्व प्रतिज्ञयैव अत् औत् तत्र न विभक्तौ तु स्माः विभक्तिस्थाः तवर्ग सकार मकाराः इत्संज्ञकाः न भवन्ति इति किल सूत्रार्थः इदानीम् अत्र संशयः भवति प्रश्नः भवति अत् औत् न विभक्तौ तु स्माः अनेन सूत्रेण इत्संज्ञा निषेधः उच्चारणार्थस्यापि इत्संज्ञा प्रवर्तते इति भवता उक्तं कथं संगच्छते इति प्रश्नः परन्तु न विभक्तौ इत्यस्य अत्र प्रवृत्तिः नास्ति मुखसुखार्थत्व प्रतिज्ञया अत्र न विभक्तौ इति सूत्रं न प्रवर्तते उच्चारणार्थस्यापि इत्संज्ञालोपयोः अंगीकारात् यद्वृद्धौ वृद्धौ पत्यावैश्वर्ये पत्यौ तकारस्य श्रवणं नास्ति एतादृश निर्देशाः संगच्छन्ते नो चेत् तत्र तकारः श्रूयेत अयं दोषः अतः उच्चारणार्थस्यापि इत्संज्ञालोपौ भवतः उच्चारणार्थानाम् इत्संज्ञां विनैव निवृत्तिः इति एकं मतम् दीक्षितादीनां मतम् उच्चारणार्थानाम् इत्संज्ञा मास्तु स्वतः निवृत्तिः इति परन्तु यत् दीक्षितादीनां वचनं वर्तते तत् न युक्तं कुतः यदि उच्चारणार्थानाम् इत्संज्ञां विना निवृत्तिः इति भवता उच्यते तर्हि अनुबन्धाः तैः किमपराधम् अनुबन्धानामपि तथैव निवृत्तिरस्तु कुतः लोपः कुतः इत्संज्ञा अतः अत्र उच्चारणार्थानाम् इत्संज्ञां विनैव निवृत्तिः इति मतं न युक्तम् पुनः अत्र आक्षेपः क्रियते उच्चारणार्थानाम् इत्संज्ञालोपौ अङ्गीक्रियते
यदि इत्संज्ञा स्यात् तर्हि अग्नौ औत् कृतः किल औत् तकारस्य इत्संज्ञा वर्तते तर्हि तित् भवति यदि तित् भवति तित् स्वरितं तेन सूत्रेण स्वरितत्वापत्तिः इति तस्य समाधानमुच्यते तित्स्वरितम् इति सूत्रे तितः प्रत्ययस्य प्रत्ययभिन्नस्य उभयोः ग्रहणं प्रसज्यते प्रत्ययभिन्नस्य वारणाय वार्तिककृता किमुक्तं तिति प्रत्ययग्रहणं कर्तव्यम् इति वार्तिककृता समाहितं तिति प्रत्ययग्रहणं कर्तव्यम् इति प्रत्ययाप्रत्यययोः प्रत्ययस्यैव ग्रहणम् इति वचनं वर्तते यत्र प्रत्ययस्य तद्भिन्नस्य ग्रहणं वर्तते तत्र प्रत्ययस्यैव ग्रहणं तेन विशेषवचनेन औपदेशिकप्रत्ययस्यैव ग्रहणम् औत् औपदेशिकप्रत्ययत्वं नास्ति स्थानिवद्भावेन प्रत्ययत्वं सम्पादनीयम् उपदेशकालिक औपदेशिक प्रत्ययत्वं तस्य नास्ति अतः दोषः नास्ति इति कश्चन समादधाति केनचित् यत् समाधानमुक्तं तत्तु न युज्यते कुतः तेन किमुक्तं प्रत्ययाप्रत्यययोः प्रत्ययस्यैव ग्रहणम् इति परिभाषा वर्तते इति किल समाहितं परन्तु तद्वचनं भाष्ये कुत्रापि न दृश्यते नैव ज्ञापकसिद्धं न लोकसिद्धं नैव भाष्ये दृश्यते अतः प्रत्ययाप्रत्ययोः इति वचनमाश्रित्य यत् समाधानमुक्तं तत्तु नोचितं पुनः शङ्कां करोति अंगसंज्ञासूत्रस्य प्रयोजनानि निरूपितानि तेषां प्रयोजनानाम् अन्यथा सिद्धत्वम् उक्तं तत्सन्दर्भे अर्थवद्ग्रहण प्रत्ययग्रहणाभ्यामेव एतानि सिद्ध्यन्ति अर्थवद्ग्रहणे नानर्थकस्य एवं प्रत्ययग्रहणाभ्यामेव प्रत्ययाप्रत्यययोः प्रत्ययस्यैव एतानि सिद्ध्यन्ति अर्थात् क्वचित् अर्थवद्ग्रहणे नानर्थकस्य क्वचित् प्रत्ययाप्रत्यययोः प्रत्ययस्यैव तर्हि भाष्ये स्पष्टमुक्तं प्रत्ययाप्रत्यययोः प्रत्ययस्यैवेति भवता किमुच्यते भाष्ये कुत्रापि न दृश्यते कथं संगच्छते इत्युक्तौ समाधीयते तद्भाष्यम् एकदेशी भाष्यम् एकदेशिना उक्तम् एकदेशिना इयं परिभाषा उक्ता नेदं सिद्धान्तिनः वचनं तदाश्रित्य आक्षेपः कर्तुं नैव शक्यते किञ्च श्नान्नलोपः तत्सूत्रभाष्येऽपि प्रत्ययाप्रत्यययोः इति परिभाषायाः अभावः ध्वनितः इयं परिभाषा नास्ति इति कथम् इत्युक्तौ अथ किमर्थं श्रमः शकारस्य ग्रहणं क्रियते श्रमः शकारस्य ग्रहणं किमर्थं न नान्नलोपः इत्येव उच्येत नात् न लोपः नकारात् परस्य नकारस्य लोपः भवति तदेव भवतु श्रमः श्नात् इति किमर्थम् इति आक्षेपं कृत्वा यदि नान्नलोपः इत्युच्येत तर्हि नन्दिता नन्दकः तत्रापि नकारात् परत्वेन वर्तते न नन्दिता नकारः तस्यापि लोपः स्यात् इति समाहितम् अनेन किं ज्ञायते किं ध्वन्यते प्रत्ययाप्रत्यययोः इति परिभाषा नास्ति इति यदि इयं परिभाषा स्यात् तर्हि नात् न लोपः नन्दकः न शब्दस्य प्रत्ययत्वं नास्ति तर्हि प्रत्ययत्वाभावादेव तत्र न लोपस्य प्रसक्तिः नास्ति
तदानीं नन्दितानन्दकः तत्र दोषप्रदर्शनम् असङ्गतं स्यात्। तेन अयमर्थः नाम प्रत्ययाप्रत्ययोः प्रत्ययस्य ग्रहणम् इति वचनं नास्ति इति व्यज्यते। एवञ्च तस्याः परिभाषायाः असत्वात् तया परिभाषया वारणं यत् वर्तते तत् न युज्यते। एवञ्च अग्नौ पूर्वमुक्तं स्वरितत्वापत्तिः अयमाक्षेपः इति इदानीं वारयितुमशक्यत्वेन अग्नौ इत्यत्र स्वरितत्वापत्तिः अर्थात् एतावता किमुक्तं प्रत्ययाप्रत्ययोः प्रत्ययस्यैव ग्रहणम् इति नास्ति इत्युक्तम्। एवञ्च तस्याः असत्वात् तया परिभाषया वारयितुमशक्यत्वेन अग्नौ औत् तित् भवति। यदि तित् भवति तर्हि स्वरितत्वापत्तिः इति आक्षेपः कृतः। तस्य समाधानमुच्यते तिति प्रत्ययग्रहणं कर्तव्यम्। अयमपि प्रत्ययः कथं स्थानिवद्भावेन अतिदेशेन एतस्यापि प्रत्ययत्वं वर्तते। परन्तु इदानीं समाधानमुच्यते वार्तिकस्थ प्रत्ययपदस्य विधानकालिकप्रत्ययत्ववति लक्षणा। इदानीम् औत् विधानकालिकप्रत्ययत्वम् औत् इत्यस्य अस्ति वा नास्ति। अतः अग्नौ इत्यत्र स्वरितत्वापत्तिरूपदोषः नास्ति। एतादृश अर्थस्वीकारादेव औत् इत्यत्र औत् इति आदेशः तत्र दित्वम् आश्रित्य अर्थात् नायं तित् किन्तु दित् इति दित्वमाश्रित्य तिति प्रत्ययग्रहणं कर्तव्यम् इति वार्तिकं प्रत्याख्यातम्। अनेन वार्तिकप्रत्याख्यानेन फलभेदः नास्ति। अत्र विचारः क्रियते। औदाद्यादेशानां दित्वमाश्रित्य तित्वं नास्ति किल, तित्वाभावात् स्वरितत्वापत्तिः नास्ति इति तद्वारणाय कृतं तिति प्रत्ययग्रहणम् इति वार्तिकं प्रत्याख्यातम् इति किल पूर्वमुक्तं। फल अभेदः आवश्यकः। औपदेशिक प्रत्ययत्वं यदि न गृह्येत तर्हि दित्वमाश्रित्य तितीति वार्तिकप्रत्याख्यानपक्षे तित्वं नास्ति तर्हि स्वरस्य प्राप्तिः नास्ति। वार्तिकप्रत्याख्यानपक्षे वार्तिकारम्भपक्षे औत् आदेशः कृतः। स्थानिवद्भावेन प्रत्ययत्वं वर्तते तर्हि स्वरः प्राप्नोति। फलभेदः वर्तते। अतः प्रत्ययग्रहणं विधानकालिकप्रत्ययत्ववत् तात्पर्यग्राहकम्। अर्थात् विधानकालिकप्रत्ययत्ववति प्रत्ययपदस्य लक्षणा इति। फलैक्याय प्रत्ययपदस्य एवं विधानकालिकप्रत्ययत्ववत् प्रत्ययपदम् इति लक्षणा स्वीकार्य एवञ्च आरम्भपक्षे प्रत्याख्यानपक्षे च फलभेदः नास्ति। अनङ्सौ सौ इत्युक्तं तत्र सप्तमी विभक्तिः ग्राह्या वा प्रथमा वा इति संशयः। सख्युरसम्बुद्धौ इति सूत्रात् असम्बुद्धौ इति पदम् अनुवर्तते इत्युक्तं। किमर्थं? सम्बुद्धेः वारणाय। सम्बुद्धौ अनङ् वारणाय। यदि अनङ्सौ इत्यत्र सप्तमी बहुवचनस्यैव ग्रहणं तर्हि सम्बुद्धौ प्रवृत्तिरेव नास्ति। तर्हि सम्बुद्धौ अनङ् प्रवर्तते तद्व्यावृत्तिः कार्या तदर्थम् असम्बुद्धिग्रहणम् इति किमर्थम् एतत् सर्वम्? अतः तद्व्यावृत्त्यर्थं कृतम् असम्बुद्धिग्रहणं व्यर्थं स्यात्। तेन अत्र प्रथमैकवचनस्यैव न तु सप्तमी बहुवचनस्य इत्यर्थः लभ्यते। अलोन्त्यात् पूर्व उपधा अन्त्यादलः पूर्वः वर्णः उपधा संज्ञः स्यात्। अन्त्यादलः पूर्वः
అంత్యాదలః పూర్వः అలేవ గృహ్యతే నతు సముదాయः. అంత్యాదలः పూర్వः అల్. శిష్టः శాస్ ధాతోః క్తప్రత్యయే శాస ఇదంఘలోః. అంత్యాదలः పూర్వः అలేవ గృహ్యతే ఇత్యుక్తత్వేన సముదాయస్య యత్వం నాస్తి. భవతు సముదాయస్య ఉపధా సంజ్ఞా. సముదాయస్య ఉపధాత్వేపి అలోంచ్యస్య ఇది పరిభాషా వర్తతే. అంత్యస్యైవ భవతి. అతః అంత్యాదలः పూర్వः అల్ ఇది కథన ఆవశ్యకత నాస్తి కిల ఇత్యుక్తౌ ప్రకృతే అలోంచ్యస్య ఇది పరిభాషా న ప్రవర్తతే. కుతః నానర్థకే లోంచ విధి అనభ్యాస వికారే ఇది కిల కాచిత్ పరిభాషా. తయా పరిభాషయా నిషేధాత్ అత్ర అలోంచ్యస్య అనర్థకః. అతః అలోంచ్యస్య ఇది పరిభాషాయాః ప్రవృత్తిః నాస్తి. హల్న్యాభ్యో దీర్ఘాత్ సుతిస్య ప్రోక్తం హల్ సూతిసి ప్రత్యయత్వం. అతః ప్రత్యయగ్రహణ పరిభాషయా తదాది ఇతి ఉపతిష్ఠతి. హలః ఇతి తద్విశేషణం. విశేషణత్వాత్ తదంత విధిః. జ్ఞాపోః ప్రత్యయత్వేన ఏకా తదంత విధిః. సుతిసి ఇచ్చనేన తదాది ఇత్యుపతిష్ఠతే ఇత్యుక్తం కిల. తద్విశేషణత్వేన అన్యా తదంత విధిః. అత ఏవ జ్ఞంత తదంత బహుశ్రేయసి. శ్రేయసి శబ్దः జ్ఞంతः భవతి, పరంతు బహుశ్రేయసి జ్ఞంతత్వం నాస్తి ఇత్యుక్తౌ జ్ఞంత తదంతయోః. జ్ఞంతత్వం శ్రేయసి, జ్ఞంత తదంతత్వం జ్ఞంతాంతత్వం జ్ఞంత తదంతత్వం బహుశ్రేయసి శబ్దస్య. ఏవంచ తతః పరస్య సులోపః సిద్ధ్యతి. సుసఖి శబ్ద విచారः. శోభనः సఖా సుసఖా ప్రాది సమాసः. సుసఖి శబ్దస్య ఘత్వమస్తి హరదత్త దీక్షితాదయः చింతయంతి. నాస్తి इति नागेशः अभिप्रैति. प्रथमतः प्राचीनमतमुच्यते. घिसंज्ञा वर्णस्य इति एकः पक्षः. वर्णान्तस्य नाम तदन्तस्य इति अन्यः पक्षः. प्रथमपक्षं स्वीकुर्मः. असखि इत्यस्य सखि भिन्नावयवौ यौ इदितौ तयोः घिसंज्ञा. असखि इत्यस्य सखि भिन्नौ एवञ्च सखि भिन्नावयवौ यौ इदितौ तयोः घिसंज्ञा इत्यर्थः. अत्र पक्षे सखि भिन्नत्वं सुसखि शब्दे वर्तते. सखि भिन्नत्वं सुसखि तदवयवः इकारः तस्य घिसंज्ञा भवति. एवञ्च असखि इति पर्युदासः. सखि भिन्न प्रातिपदिकान्त्ये प्रातिपदिकान्त्य इवर्णादेरेव ग्रहणम्. सखि भिन्न प्रातिपदिकान्त्य इवर्णादेरेव ग्रहणात् कृतं सखि इति समुदायावयवः इकारः. तथापि समुदायस्य प्रातिपदिकत्वं नास्ति. अतः कृतं सखि इति समुदायस्य घिसंज्ञापत्तिः नास्ति. तदन्तसंज्ञापक्षे सख्यंत भिन्ना इति नार्थः. कुतः पर्युदस्यमान सखि शब्दस्य विशेषणत्वं. विशेषणत्वेन अन्वययोग्य विशेष्यं नास्ति. अतः अन्वययोग्य विशेष्यस्य असन्निधानात् शब्दरूप विशेष्यम् अध्याहर्तव्यम्. अतिप्रसंगात् तत्र तदन्त विधिः न भवति. तर्हि तदन्त संज्ञापक्षे सख्यन्ता इति नार्थः. तर्हि अर्थः कथं वक्तव्यः? सखि भिन्नौ यवर्णो वर्णान्तौ इत्यर्थः. प्रकृते सखि भिन्नः यः यवर्णान्तः सुसखि. एवञ्च प्राचीनमते वर्णसंज्ञापक्षे तदन्तसंज्ञापक्षे च सुसखि शब्दस्य घिसंज्ञा सिद्ध्यति. इदानीं नागेशस्य मतं विव्रियते. यस्येति च इति सूत्रभाष्यात् सखि शब्दस्य तदवयवे लक्षणा. एवञ्च सख्यवयव भिन्नयोः इदुतोः
घिसंज्ञा इत्यर्थः वर्णसंज्ञापक्षे। इदानीं सुसखी सख्यवयव एव भवति इकारः। कुतः? सुसखी इत्यत्र सखी वर्तते किल, सख्यवयवः इकारः, सख्यवयव भिन्नः न भवति, अतः सुसखी शब्दस्य घिसंज्ञा नास्ति। प्राचीनमते घिसंज्ञा वर्तते, नव्यमते घिसंज्ञा नास्ति। अत्र सखिशब्दस्य तदवयवे लक्षणा इत्युक्तं किल, सखिशब्दस्य तदवयवे लक्षणा, तत्र भाष्यं प्रमाणम्। अत्वसन्तस्य च धातोः पिण्डग्रह पिण्डं ग्रसते पिण्डग्रह एतत् सिद्ध्यर्थं धातुपदस्य तदवयवे लक्षणा स्वीकृता भाष्ये। पिण्डं ग्रसते क्विप् प्रत्ययः, सुप् पिण्डग्रस् हलिङ्यादि लोपः, सोः लोपः, ऋत्वम् अनन्तरं विसर्गे पिण्डग्रह। अत्वसन्तस्य च धातोः धातुपदस्य धात्ववयवे अर्थात् धात्ववयव भिन्न इत्यर्थः। एवञ्च धातुपदस्य यदि यथाश्रुतार्थकत्वम् अर्थात् धातु भिन्न इत्यर्थः स्वीक्रियते तर्हि ग्रस् तस्य धातुत्वं भवतु, पिण्डग्रस् तस्य धातुत्वं नास्ति, तर्हि पिण्डग्रस् अत्वसन्तस्य च धातोः दीर्घापत्तिः तद्वारणाय धातुपदस्य तदवयवे लक्षणा स्वीकार्य। धात्ववयव भिन्नः यः अस् तदन्तस्य दीर्घः इति प्रकृते दीर्घापत्तिः दोषः नास्ति। तत्र यथा लक्षणा तथा असखी इत्यत्रापि सखी शब्दस्य तदवयवे लक्षणा। अधातोः एतद्घटक धातुपदस्य तदवयवे लक्षणायां भाष्यकैयटग्रन्थः प्रमाणत्वेन प्रदर्श्यते। उगितचां सर्वनामस्थाने अधातोः इति सूत्रम् नुमागमः विधीयते। अधातोः उगितः न लोपिनः अंचतेश्च नुमागमः। कदा? सर्वनामस्थाने परे। गोमन्तमिच्छति, इदानीं गोमन्तमिच्छति, गोमान् इति शब्दः मधुबन्तः। इदानीम् इच्छार्थे क्यच् गोमत्य धातुत्वं वर्तते, ततः कर्तरि क्विप् अल्लोपः गोमत्। ततः प्रथमैकवचनम् अत्वसन्तस्य च धातोः दीर्घे नुमि यथा गोमत् शब्दः तद्वत् अत्रापि गोमान् दीर्घे गोमान् इति भवति। उगितचाम् इति सूत्रे अधातोः इति योगविभागः क्रियते। तस्य को वार्थः? अधातोः इति योगविभागसामर्थ्यात् अवस्थान्तरेपि यस्य अधातुत्वं दृष्टं सम्प्रति धातुत्वेपि नुं प्रवर्तते इति। प्रकृते गोमत् शब्दः आदौ धातुः न, मधुबन्तः तद्धितान्तः। एवञ्च यस्य अधातुत्वं दृष्टं सम्प्रति धातुत्वेपि नुं प्रवर्तते। एवञ्च अधातोः इति योगविभागेन नुमि गोमान् इति रूपं सिद्ध्यति इति प्रतिपादितं वर्तते भाष्ये। गोमान् एवं रीत्या नुं साधनेपि अत्वन्तस्य गोमत् इत्यस्य धातुभिन्नत्वाभावेन, धातुभिन्नत्वं नास्ति गोमत् इत्यस्य, तत्र कथं दीर्घः इति शङ्कायां कैयटः वदति। अधातोः इति योगविभागः किल, तत्र असन्तस्य एकदेशस्यैव अनुवृत्तिः, अत् इति नानुवर्तते। एवञ्च अत्वन्तस्य अधातोः इति पर्युदासः नास्ति। एवञ्च गोमान् तत्र दीर्घः सिद्ध्यति। असन्तः यः धातुभिन्नः तस्य उपधायाः दीर्घः इत्यर्थे पिण्डग्रस् इति समुदायस्य असन्तत्वं वर्तते, धातुभिन्नत्वं वर्तते, तर्हि दीर्घापत्तिः दोषः।
तद्वारणाय धातुपदस्य तदवयवे लक्षणा अवश्यम् अंगीकार्य। असः धात्ववयवत्वं पिण्डग्रस् ग्रस् असः धात्ववयवत्वेन दीर्घापत्तिः नास्ति। अतः एतद् भाष्य प्रामाण्यात् सखि शब्दस्य तदवयवे लक्षण तदन्त संज्ञापक्षेपि असखि योरेव विशेषणं सख्यवयव भिन्नौ यौ इवर्णो वर्णौ तदन्तयोः एवमर्थः। अत्र पक्षेपि सुसखि अस्य घिसंज्ञापत्तिः नास्ति। सखि शब्दस्य तदवयवे लक्षणा स्वीकारे यस्येति च इति सूत्रस्थं भाष्यं प्रमाणम्। तत्र इवर्णस्य ईकारे लोपविधानस्य फलं किं प्रदर्शितम्? अतिसखेरागच्छति इति फलं प्रदर्शितम्। तत्र उपपादनं करोमि। अतिसखेरागच्छति अतिसखेः घिसंज्ञा गुणः। कथम् अतिसखेः? सखि शब्दात् सख्यसिष्वीति भाषायां ङीष् प्रत्ययः स्त्रियां सखि ई यस्येति च इकारलोपे सखी सखीमतिक्रान्तः अतिसखिः गोस्त्रियोरुपसर्जनस्य। अत्र असखीति निषेधस्य अप्रवृत्त्या घिसंज्ञायाम् अतिसखेः गुणः सिद्ध्यति। इवर्णस्य ईकारे परे लोपः विहितः किल? यदि लोपविधानं न स्यात् तर्हि सखि ई सवर्णदीर्घः पूर्वान्तवद्भावेन सखि शब्दत्वादिदेशः। समासोत्तरं तत्र उपसर्जनहर्स्वे कृतदीर्घे पूर्वान्तवद्भावेन अतिदिष्टस्य सखि शब्दत्वस्य स्थानिवद्भावेन ह्रस्वान्ते अतिदेशः। तदानीं घिसंज्ञा न स्यात्। सखि ई कृतदीर्घे सखि शब्दत्वम् अतिदिष्टं ह्रस्वान्त तत्र सखीमतिक्रान्तः उपसर्जनः ह्रस्वः कृतः। तदनन्तरं समासः अतिसखि कृतदीर्घे पूर्वान्तवद्भावेन अतिदिष्टस्य सखि शब्दत्वस्य स्थानिवद्भावेन इदानीम् अतिसखि। अत्रापि अतिदेशे घिसंज्ञा न भवेत्, घिसंज्ञा न स्यात्। अतिसखेः इति रूपं न सिद्ध्येत्। हरदत्तमतानुरोधेन असखि इत्यस्य सखि भिन्नम् इत्यर्थः किल? तर्हि अतिसखि समुदायस्य सखि भिन्नत्वेन घिसंज्ञा निर्बाधा। इकारस्य ईकारे परे लोपविधानस्य अतिसखेरागच्छति इति फलप्रदर्शनपरं भाष्यम् असङ्गतं स्यात्। अतः प्राचीनोक्तं न युक्तं भाष्य प्रामाण्यात् सखि शब्दस्य तदवयवे लक्षण सुसखि शब्दस्य घिसंज्ञा नास्ति। अयं भाष्यारूढः सिद्धान्तः।